भूमिर्न तोयम् न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न वर्णा न वर्णाश्रमाचार धर्मा न मे धारणा ध्यानयोगादयोऽपि अनात्माश्रयाहं ममाध्यासानात् तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न माता पिता वा न देवा न लोका न वेदा न यज्ञा न तीर्थं ब्रुवन्ति सुषुप्तौ निरस्तातिशून्यात्मकत्वात् तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न साङ्ख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न चोर्ध्वं न चाधो न चान्तर्न बाह्यं न मध्यं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वादखण्डैकरूपः तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न शुक्लं न कृष्णं न रक्तं न पीतं न कुब्जं न पीनं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधो विकल्पासहिष्णुः तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न जाग्रन्न मे स्वप्नको वा सुषुप्तिः न विश्वो न वा तैजसः प्राज्ञको वा अविद्यात्मकत्वात्रयाणां तुरीयः तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् अपि व्यापकत्वाधितत्वप्रयोगात् स्वतः सिद्धभावादनन्याश्रयत्वात् जगत्तुच्छमेतत् समस्तं तदन्यत् तदेको वशिष्ठ शिवः केवलोऽहम् तदेको वशिष्ठ शिवः केवलोऽहम् न चैकं तदन्यद्वितीयं कुत स्यात्
ನ ವಾ ಕೇವಲತ್ವಂ ನ ಚಾ ಕೇವಲತ್ವಂ ನ ಶೂನ್ಯಂ ನ ಚಾ ಶೂನ್ಯಮದ್ವೈತಕತ್ವಾತ್ ಕಥಂ ಸರ್ವವೇದಾಂತಸಿದ್ಧಂ ಬ್ರವೀಮಿ ಕಥಂ ಸರ್ವವೇದಾಂತಸಿದ್ಧಂ ಬ್ರವೀಮಿ ಕಥಂ ಸರ್ವವೇದಾಂತಸಿದ್ಧಂ ಬ್ರವೀಮಿ.